अत्र ई-पाठशालायां भवतां समेषां हार्दिकं स्वागतम्। अहमस्मि रामसलाही द्विवेदी इत्यभिधेयः। तत्र लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विद्यापीठं सुप्रसिद्धं स्थानं। तत्रैव अहं व्याकरण विभागे सहायकाचार्यपदे नियुक्तोऽस्मि। अद्य वयं सर्वे सम्भूय व्याकरणशास्त्रविषयकं यद्विशिष्टमध्ययनं तत्तोपक्रमे आचार्यस्य भर्तृहरेः मतम् अभिलक्ष्य कालशक्तिविषयकं किमपि व्याख्यानं पठिष्यामः। भवन्तः जानन्त्येव यत् कालस्य अस्ति कियद् माहात्म्यम्। अयञ्च कालः सर्वं कलयति, सर्वं जनयति, सर्वं च उत्पादयति, सर्वं च स्थापयति। अतः कालशक्तिविषये अस्माकम् अध्ययनं नितान्तम् अपेक्षितम्। भर्तृहरेः यावान् सिद्धान्तः कालविषयकः स सिद्धान्तः अत्यन्तं महत्त्वपूर्णः। अत्र पूर्वस्मिन् पाठे वयमधीतवन्तः यत् शब्दब्रह्मणः दशाद्वयी वर्तते। एकादशा संवर्तावस्थापन्ना, द्वितीया दशा विवर्तावस्थापन्ना। उभयत्रापि विवर्तावस्थायां भेदाः परिलक्ष्यन्ते। संवर्तावस्थायां तु किमपि भेदविशेषः न परिलक्ष्यते, तथापि तस्य सर्वविकल्पातीतत्वं तु प्रतिभात्येव। अतः विवर्तावस्थायां शब्दब्रह्मणः या दशाद्वयी प्रतिपादिता अस्ति सा दशाद्वयी कीदृशी अस्ति, कियन्तः तत्त्वप्रकाराः सम्भवन्ति। निर्विकल्पेपि सर्वविकल्पातीतेपि शब्दब्रह्मणः कथं भेदाः अवलोक्यन्ते, तत् नियामकं किमस्ति। अतः तत्र अविद्यायाः सञ्चारः कथं प्रवर्तते। एवं कृत्वा अविद्यायाः मध्ये अविद्यायाः उपक्रमे तत्र कालशक्तेः कतिविधः प्रयोगः, किमस्ति कालशक्तेः माहात्म्यम् इत्यतः सर्वं वयम् अत्र पठिष्यामः। पुनश्च कालशक्त्युपक्रमे प्रथमं कालस्य किं लक्षणं, कालस्य किं कार्यं, कालस्य किं स्वरूपमस्ति, कालशक्तिः स्वतन्त्रा शक्तिरस्ति वा न वा, कालशक्तिविषये अन्येषाम् आचार्याणां कानि कानि मतानि सन्ति, कतिविधाः कालाः सम्भवन्ति इत्यादि विषयाः अद्य अध्ययनाय उपस्थिताः सन्ति। तत्र प्रथमं कालस्य स्वरूपं, कालविषयकं किमपि तत्त्वम् अत्र विचारयामः। भवन्तः जानन्ति यत् शब्दब्रह्मणः ये हि विकाराः विवर्तभावाः सम्पन्नाः, तत्र अविद्याशक्तिः मुख्यं कारणं वर्तते। तत्रापि अविद्याशक्तेः या प्रमुखा शक्तिः अस्ति, यस्याः नाम कालशक्तिरस्ति, सा कालशक्ति एका अस्ति। तत्र भेदाः परिलक्ष्यन्ते, तथापि ते भेदाः वास्तविकाः न सन्ति। ते तु भेदाः अध्यारोपिताः, अध्यासिताः, परिकल्पिताः सन्ति। उक्तञ्च स्वयमेव आचार्येण भर्तृहरिणा सा च कारिका उपस्थाप्यते। अध्याहितकलामस्य कालशक्तिमुपाश्रिताः जन्मादयो विकारा षट् भावभेदस्य योनयः। अस्याः कारिकायाः अयमभिप्रायः, या कालशक्तिरस्ति सा कालशक्ति अध्याहितकला अस्ति। अर्थात् अध्याहिताः, आरोपिताः, अध्यस्ताः, अध्यस्ताः प्रकल्पिताः कलाः भेदाः यस्याः यस्यां वा सा अध्याहितकला शक्ति उच्यते। आरोपित भेदवती शक्ति इत्यर्थः। सा च आरोपित भेदवती शक्ति का अस्ति, कीदृशी अस्ति, यस्याः विषये वयम् अध्ययनं कुर्मः, सा च कालशक्तिरस्ति। भिन्ना सा च कालशक्ति कस्य अस्ति, सा च कालशक्ति ब्रह्मणः अस्ति। अध्याहितकलां यस्य शब्दब्रह्मणः अध्याहितकलां कालशक्तिम् उपाश्रित्य जन्मादयः षड्विकाराः, ये षड्विकाराः भावभेदस्य योनयः कारणानि भवन्ति। एवं भूताः या च कालशक्ति तस्याः विषये इदानीं विचार्यते। अस्यां कारिकायां इयं कालशक्तिः
अध्याहित कला समाहिता अनैव कालशक्त्या जन्मादयः षड्भाव विकाराः उत्पद्यन्ते। पुनश्च यद्यपि व्याकरणशास्त्रे कालस्य स्पष्टम् आचार्येण पाणिनिना किमपि लक्षणं न उपात्तं, यतोहि उक्तं काशिकाकारेण अकालिकमेतद्व्याकरणम् अर्थात् काललक्षणशून्यमेतत्, तथापि भगवता भाष्यकारेण कालस्य लक्षणम् उपात्तमेव। तथा च कालः परिमाणिना इत्यस्मिन् सूत्रे येन मूर्तीनाम् उपचयाः अपचयाश्च परिलक्ष्यन्ते तं कालमाहुः इत्यर्थः। उपचयः नाम विकारः, अपचयो नाम क्षयः। मूर्तिपदार्थः देशकालादिविभागेन विभक्तः कश्चित् साकारः पदार्थः, कश्चित् आकृतिविशिष्टः पदार्थः। ये खलु मूर्तिमन्तः पदार्थाः भवनानि सन्ति, पृथिवी अस्ति, यावन्तोऽपि आकारविशेषाः ते सर्वे मूर्तिमन्तः पदार्थाः। तेषां मूर्तिमतां पदार्थानां ये उपचयाः अपचयाश्च भवन्ति तत् मुख्यं कारणमस्ति कालस्य। अतः येन तत्त्वेन मूर्तीनाम् उपचयाः अपचयाश्च परिलक्ष्यन्ते तदेव तत्त्वं कालपदेन अवधीयमानं भवति। अत्र विचारणीयं भवति तरु तृण लता प्रभृतीनां कदाचित् उपचयः अन्यथा तु उपचयः सा प्रत्यन्तरा विशेषेऽपि यत्कृतः स कालः इत्यर्थः। कालस्य किं स्वरूपमस्ति? अयं कालः नित्यः वर्तते, अयं कालः एकः वर्तते। अत्र येन मूर्तीनाम् उपचयाश्च अपचयाश्च परिलक्ष्यन्ते, अत्र किमस्ति? येन इति पदमस्ति, तत् तृतीयान्तमस्ति, तत् एकवचनमस्ति। एकवचनविधानेन परिलक्ष्यते यत् कालः एक एव। येन कालस्य एकत्वं सुतरां सिद्ध्यति। अयं च कालः नित्यः। कथमिति स्वयमेव भगवान् भाष्यकारः वदति नित्ये कालनक्षत्रे नक्षत्रेण युक्तः कालः इत्यस्मिन् सूत्रे। पुनश्च भर्तृहरिरपि सिद्धान्तभूतं तत्त्वं स्वमुखेन प्रतिपादयति। मूर्तीनां येन भिन्नानाम् आचयापचयाश्च पृथक् लक्ष्यन्ते परिमाणेन सर्वासां भेदयोनिना। अर्थात् यः भावः तत्र निर्दिष्टः सैव भावः उदरीकृत्य अस्यां कारिकायाम् उपनिबद्धयामास आचार्यः भर्तृहरिः। एकोऽपि कालः कथं भेदवशात् कथम् अध्याहितकलः ज्ञायते अत्र अस्ति कारणं स्वयमेव भाष्यकारः भगवान् पतञ्जलिः प्रतिपादयति। स च वदति एकोऽपि कालः आदित्यगतिवशात् पुनरावृत्त्या माससंवत्सरादिरूपेण विपरिणम्यते। तस्यैव कयाचित् क्रियया युक्तस्य अहरिति भवति, रात्रिति भवति। तेन स्पष्टं भवति यत्र काले सूर्यस्य या गतिरस्ति तया गत्या कालस्य तादात्म्यभावो यदा भवति तदैव किं भवति, काले भेदाः परिलक्ष्यन्ते। ते च भेदाः यद्यपि आदित्यगत्या अध्यारोपिताः अध्यासिताः तथापि काले भेदमेव ते प्रतिपादयन्ति। कालस्य भेदत्वं स्पष्टं परिलक्ष्यते। अतः तत्र अस्माकं प्रमुखः विषयः कालस्य भेदाः कियन्तः सन्ति, कथं कालः भेदाय परिकल्पते इति विचारयामः। तत्र अध्याहितकलां यस्य अध्याय इत्यत्र कारिकायाम् अध्याहितकला तु वर्तते। अर्थात् स्पष्टमेव सूर्यगत्या एव भेदाः भवन्ति, विविधाः भेदाः भवन्ति। ते च भेदाः बहुविधाः भवन्ति। अन्यत्र शास्त्रे कालस्य विषये भगवत्ता एव प्रतिपादिता वर्तते। स्वयमेव गीतायां भगवान् कृष्णः एवं वदति कालोऽस्मि लोकक्षयकृत् प्रबुद्धः। अर्थात् लोकस्य क्षयकृत् प्रबुद्धकृत् अहं कालः एव। यत् लोकस्य अत्यद्यपि कालशब्दः अन्यस्मिन् अर्थे वर्तते तथापि या उपचयापचयाश्च कालाः येन मूर्तीनाम् उपचयापचयाश्च परिलक्ष्यन्ते अपचयपदमङ्गीकृत्य अत्र वाक्यम् अनुदितमस्ति। पुनश्च भगवत्पादशङ्कराचार्याः अस्माकं प्रतिष्ठिताचार्याः अस्य कालस्य देवतात्वमपि प्रतिपादयन्ति। तथा च धूमो रात्रिस्तथा कृष्णः षण्मासात् उत्तरायणं तत्र चान्नमसं ज्योतिर्योगी प्राप्य निवर्तते अग्निज्योतिरहं शुक्लः षण्मासा उत्तरायणं तत्र प्रयाता गच्छन्ति ब्रह्मविदो जनाः।
अत्र पद्धद्वयस्य व्याख्याने भगवान् शंकराचार्यः कालस्य देवतात्वं प्रतिपादयन्ति। भर्तृहरिमते तु अयं कालः शब्दब्रह्मणः शक्तिरस्ति। अतः स कालः विभुर्भवति, भवान् भवति, स्वरूपेण च स कालः परिवर्तते। इत्थञ्च परिकल्पयितुं शक्यते यथा जलस्य उद्धारणं, यथा जलम् आह्रियते तत् केनचित् यन्त्रवशात् आवर्ततरङ्गाः प्रतिभासन्ते। वस्तुस्तु जले तरङ्गाः क्रमः आवर्तादयः वस्तुतः न सन्ति, तत् कस्यचित् यन्त्रस्य क्रियावशात् आवर्तादयः प्रतिलक्ष्यन्ते। अतः कालशब्दस्य विभुत्वमस्ति, कालशब्दस्य व्यापकत्वमस्ति। पुनश्च एका व्युत्पत्तिर्भवति कालयति क्षिपति कालाः भावपर्यायाः, अर्थात यह कालयति क्षिपति सर्वं संसारचक्रे उत्पत्त्यर्थं वृद्ध्यर्थं विनाशार्थं वा प्रक्षिपति स एव कालपदेन अभिधीयते। एवमेव अयं कालः परब्रह्मणः स्वतन्त्रा शक्तिः अस्ति। अस्य कालस्य सत्यत्वमस्ति, अस्य कालस्य भावत्वमस्ति। सा सर्वं प्रकाशयन् कालयति भूतानि इति कालः इमामपि व्युत्पत्तिं प्राप्नोति। इदञ्च अयं कालः विभुरस्ति, स्वतन्त्रः अस्ति। कालशक्तिविषये पुनः एवम् अस्माकं ज्ञानमस्ति। एवं प्रकारेण सूर्यगतेः सन्निधानात् अथवा सूर्यगत्या संक्रमणात् कालस्य विविधाः भेदाः भवन्ति, परन्तु वस्तुतः कालः एकैव। स च कालः शब्दब्रह्मणः स्वतन्त्रा शक्तिः अस्ति। अत्र कालशक्तिविषये बहुविधाः विचाराः प्राप्यन्ते। मुख्यतः भर्तृहरिणा आचार्येण कालशक्तेः द्विधा विभागः प्रकल्पितः। एकः विभागः प्रतिबन्धकतां सर्जयति, द्वितीयः विभागः अभ्युज्ञां साधयति। इयञ्च अभ्यनुज्ञा कार्याय प्रकल्पते, प्रतिबन्धकता च निरोधाय प्रकल्पते। स्वयंच भर्तृहरिः इमां कारिकाम् उपस्तौति। सा च कारिका वर्तते यदि न प्रतिबद्धनीयात् प्रतिबन्धं च नोत्सजेत् अवस्था विधिकीरेण पौर्वापर्ये विना कृताः। अत्रिदम् अवगन्तव्यं यत् कालतत्त्वस्य एका शक्तिः प्रतिबन्धनं करोति, अपरा शक्तिः अभ्युनुज्ञां साधयति। उक्तञ्च स्वयमेव भर्तृहरिणा तमस्य लोकयन्तस्य सूत्रधारं प्रचक्षते। प्रतिबन्धाभ्यनुज्ञां तेन विश्वं विभज्यते। अयं भावः वर्तते यत् सर्वोऽपि लोकः यन्त्रवत्। यथा कश्चित् पक्षिणां सञ्चालकः जनः वर्तते, एकेन यन्त्रेण कञ्चित् पक्षिणं स उत्थापयति, अन्यञ्च पक्षिणं पुनः स्थाने नियोजयति। यथा यन्त्रेण कस्यचित् उत्थापनं कस्यचित् अवस्थापनं जनेन स्पष्टम् अवलोक्यते, तथैव अत्रापि कालशक्तिः कस्यचित् प्रतिबन्धकतां करोति, कश्चित् अभ्युनुज्ञां साधयति। स्पष्टम् अवलोकयामः। अयं भेदव्यवहारः शास्त्रे बहुधा वर्तते। यथा पश्यामः, एक एव ऋतुविशेषः भवति, तस्मिन् ऋतुविशेषे काले किं भवति, यथा वसन्तः गृहीतां, वसन्ते कोकिलादयः कूजन्ति, अन्ये जन्तवः अन्ये पक्षिणः न वदन्ति। यानि सस्यानि भवन्ति तानि सस्यानि उत्पद्यन्ते, अन्यानि सस्यानि अन्ये तु पदार्थाः अवरुध्यन्ते। एवं क्रमेण स्पष्टं वर्तते यत् कालशक्तिः काञ्चित् शक्तिं प्रतिबन्धयति, काञ्चित् शक्तिम् अभ्युनुज्ञाय प्रयोजयति। इयञ्च कालशक्तिः सहकारिणी शक्तिः अस्ति। अतः केषाञ्चित् मते दर्शनान्तरीयरीत्या अस्याः कालशक्तेः दर्शनान्तररीत्या सहकारित्वम् अङ्गीकृतम्। अस्माकं मते तु स्वतन्त्रा शक्तिः इति स्पष्टः सिद्धान्तः, परन्तु अन्ये नैयायिकादयः अस्याः कालशक्तेः साहाय्यमेव स्वीकुर्वन्ति। ते च मन्वते इयञ्च कालशक्तिः अन्यैश्च कारणैश्च स्वकीयं समवधानं यथा साधयति तथैव कार्यस्य उत्पत्तिर्जायते। अतो न स्वतन्त्रा अपि तु सहकारिणीभूता शक्तिः कालशक्तिरस्ति इति तेषां स्पष्टं मतमस्ति। प्रत्यवस्थं तु कालस्य व्यापारोक्तव्यवस्थितः काले विश्वात्मा व्यापारः इति कथ्यते। अस्माकं मते यावन्तो भेदाः भवन्ति तेषां समेषां भेदानां भेदकत्वं मुख्यरूपेण कालस्य वर्तते। अयं भावः
अनुग्राहकत्वं प्रतिबन्धकत्वं च कालस्य व्यापारः स्पष्टः। अनेन रूपेण सर्वोऽपि भेदः विश्वात्मा प्रतिपदिवाच्यः भवति। काल एव सर्वत्र विश्वात्मनि उपचर्यते। एकस्मिन् वृक्षे नानाविधानि किसलयानि अभिनवपत्राणि भवन्ति। तत्र किसलयस्य स्वरूपं हरितवर्णं भवति, कश्चित् नूतनवर्णं भवति, किसलायितं भवति। एवं प्रकारेण यावन्तोऽपि विविधाः भेदाः परिलक्ष्यन्ते ते च भेदाः सर्वे कालकृता एव भवन्ति। अतः अनुकूलेषु कालेषु प्रतिफलिताः भवन्ति, अन्यच्च सर्वं कालानुकूलेनैव परिणमते। अतः कालस्य विश्वरूपता अपि स्पष्टा भवति। उक्तञ्च भर्तृहरिणा स्वयमेव प्रतिबद्धास्तेन चित्रा विश्वस्य वृत्तयः ता सा एवानुजानाति यथा तन्तुः शकुन्तिका। अर्थात अनेनैव कालतन्त्रेण सर्वाः विश्वस्य विचित्राः शक्तयः वर्तन्ते, प्रतिबद्धाः वर्तन्ते। अयमेव कालः सर्वस्य भेदस्य जनकः इति स्पष्टमेव अस्माभिः अनुभूयते प्रतीयते च। धर्मशास्त्रस्यापि मतम् अस्माकं मतं पुष्णाति। तथा स्पष्टमेव अहरः सन्ध्यामुपासीत् इति वाक्येन समेषां मुख्यं कर्म सन्ध्योपासनादिकं। तच्च सन्ध्योपासनादिकं यदि समये भवति तर्हि पुण्याय लाभाय उताहो जन्मान्तरीय विघ्नविनाशाय परिकल्पते। यदा तु तदेव सन्ध्योपासनं तदेव सर्वं कर्म समये न भवति तदा निष्फलत्वमुपैति इति अस्माकं कश्चित् आगमिकः धर्मशास्त्रीयः सिद्धान्तः स्पष्टः। उक्तञ्च सुकाले सेविता संध्या नित्यं कामदुधा भवेत्, अकाले सेविता सा च संध्या बंध्या बधूरिव। यथा अकाले सेविता संध्या तथा बंध्या बधू भवति तस्यां किमपि नोत्पादयितुं शक्यते, तथैव अकाले कृता संध्या निष्फला भवति। अकाले कृता संध्या निष्फला भवति तस्यां संध्यायां किमपि माहात्म्यं नावतिष्ठते। एवमेव प्रकारेण अस्य कालस्य माहात्म्यम् अंगीकरणीयं। पुनश्च विचारयामः एवं विधानि बहुविधानि शास्त्राणि अपि भवन्ति। यथा येषां शास्त्राणां कृते येषां मन्त्राणां कृते इयं कालशक्तिः यथा अभ्युनुज्ञां दत्ते ते मन्त्राः ताश्च वाचाः पुण्याय परिकल्प्यन्ते, येषां प्रतिबन्धनं करोति ताश्च वाचाः अवरोधम् अवाप्नुवन्ति। यथा भट्टनागेशेन उक्तं लघुशब्देन्दुशेखरे किमुक्तम् अस्य वेदांगत्वम्। इदानीम् अस्य वेदांगत्वं तात्पर्यमिदमस्ति एते शास्त्रविशेषाः वर्तन्ते समेषां समानं फलं, परन्तु पाणिनीव्याकरणस्यैव अद्यत्वे वेदांगत्वेन अभ्यनुज्ञा प्राप्ता अस्ति। अन्यानि व्याकरणानि कालशक्तेः प्रतिबन्धकशक्त्या अवरुद्धानि सन्ति। अत्र इदमेव तात्पर्यम् अवगन्तव्यम्। पुनश्च अद्यत्वे तु पाणिनीयमेव, अर्थात् आगमशास्त्रस्य फलानुरोधेन वक्तव्यम्। अद्यत्वे तु पाणिनीयस्य को अभिप्रायः, अर्थात् पाणिनीयशास्त्रस्यैव इदानीम् अभ्युनुज्ञाधिकता अस्ति। एवं प्रकारेण उच्यते अस्मिन् समये यदि अयं मन्त्रः जप्यते तदा लाभः, नो चेत् न लाभः, अलाभः किमपि न भवति। तत् किमस्ति कारणं, तत् सर्वत्र कालशक्तेरेव महिमा परिगीयते। पुनश्च कालस्य बहुविधाः भेदाः भवन्ति। इयञ्च कालशक्तिः जन्मादयो विचाराषट् भावभेदस्य योनयः इत्यत्र किं भवति मुख्यं कारणं, तत्र भावविकाराः षड्विधाः भवन्ति। प्रथमं कश्चित् पदार्थः जनिं लभते, अतः तस्य जन्म भवति। उत्पत्तिः प्रथमक्षणे, द्वितीयक्षणे स्थितिः, तृतीयक्षणे विपरिणामः, ततो वर्धनं, वर्धनानन्तरं कश्चित् ह्रासः, ततो विनाशः। एवं प्रकारेण षड्भावविकाराः भवन्ति। जन्म तत् एकः भावविकारः, स्थितिः द्वितीयः भावविकारः, विपरिणामः तृतीयः भावविकारः, तत् वर्धनं तुरीयः भावविकारः, अपक्षयः पञ्चमः भावविकारः, विनाशः किं भवति षड्भावविकारः, षष्ठः भावविकारः परिकल्प्यते। अतः एषु भावविकारेषु मुख्यं कारणत्वं कस्य अस्ति, मुख्यं कारणत्वं कालशक्तेरेव अस्ति। षड्भावविकाराः भवन्ति
उक्तं च पूर्वमेव येन मूर्तीनाम् उपचयाः अपचयाश्च लक्ष्यन्ते स एव कालः। पुनश्च पराशक्तिर्विबुधैः श्रूयते इत्यादि अन्यान्यपि वाक्यानि पराशक्तिः विबुधैः श्रूयते, अस्य शक्तिः परा अस्ति, अस्य विविधा शक्तिरस्ति, एवं प्रकारेण कालस्य महिमा परिगीयते। यदि कालः न स्यात् तर्हि कश्चित् विकारः एव न स्यात्, किमपि तत्त्वमेव न उत्पद्येत। सूर्यसन्निधानेन सर्वमेतत् विपरिणमते अवतिष्ठते, सर्वमेतत् षड्भावविकाराय परिकल्पते। भगवान् भाष्यकारः अपि अकथितं च सूत्रे ततो अपायेन युज्यते तत् कालक्रियायाः एव समवधानम् अपाये नियुक्तमस्ति। अत्र कारिकायां भावविकाराः इत्यत्र विकारशब्दस्य कः अर्थः विचार्यते। स्पष्टमस्ति, अस्माकं वैयाकरणानां सिद्धान्ते विवर्तवादः अङ्गीकृतः, अतः एव कालशक्तेः विवर्तोपक्रमे एव साहाय्यम् अस्माकम् अभिमतमस्ति। तत् विकारशब्दस्य परिणामार्थः नावगन्तव्यः। यथा वेदान्ते ब्रह्मणः तादात्म्येन अध्यासकेन नानात्वम् उपपद्यते, अत्रैव अविद्यायाः सन्निधाने व्यवहारकाले सत्तारूपं कार्यशक्तिभिर्जन्मादिरूपताम् एव प्रतिभासते। पुनश्च इदमाकलनीयं भवति यत् ब्रह्मतत्त्वं सर्वभावेषु मसात्मसु समानरूपेण कथमनुगतमस्ति। मिथ्याभूताः पदार्थाः तत् कथमनुसज्जन्ते, अत्विषये अस्माकं स्पष्टमतमस्ति। तिरोभावाभ्युपगमे भावानां सैव नाशिता, लब्धक्रमे तिरोभावे नश्यतीति प्रतीयते। अस्य अभिप्रायः एवम् अवगन्तव्यः, यथा अद्वैतवादे सत्तारूपब्रह्मणः कारणात्मना सकलोऽपि प्रपञ्चः सद्रूपतया भासते, तथैव वेदान्तमतानुसारं सत्कारवादेऽपि अत्र व्यवस्था अनुगन्तव्या भवति। पुनश्च भावानां कारणात्मना सतां नित्यपदार्थानामपि स्वेषु कारणेषु एव समावेशः अङ्गीक्रियते। पुनश्च तत्र तिरोभावरूपा नाशिता संहृतक्रमा सिद्धारूपा क्रिया नाशपदा विधेया भवति। क्रियात्वस्य आरोपेण नश्यति इत्यादि आख्यातपदसन्निधानेन तिरोभावरूपता च प्रतीयते। अयमेव तिरोभावः आगमस्य नाम अपूर्वः शब्दोपजनः इत्यादि कृत्वा भाष्यकारेण अभिमतः प्रतिपादितस्य। पुनः इदानीम् अवगन्तव्यं यत् कालस्य क्रियया सह कथमस्ति तादात्म्यं। पुनश्च स्पष्टं वाक्यं वर्तते, क्रियाभेदाय कालस्तु संख्या सर्वस्य भेदिका। अर्थात् क्रियाभेदाय कालस्तु क्रियाकालयोः कश्चित् तादात्म्यसम्बन्धः कश्चित् प्रगाढः सम्बन्धः परिकल्पितः। तात्पर्यमिदमस्ति, काचिदपि क्रिया कालशक्तिव्यतिरिक्ता न भवति, सर्वत्रैव क्रियाशक्तिरपि कालशक्त्या समाविष्टा एव भवति। अतः कालक्रियाव्यतिरिक्तो कदाचिदपि नानुभूयते। तेन स्पष्टमस्ति, क्रियासन्निधाने नानात्वमुपगच्छति अयं कालः। अतएव कालस्य बहुविधाः भेदाः अहः नक्षत्रं यथा कस्यचित् जनस्य बहुविधाः अभिधेयाः भवन्ति, यथा तक्षा अयस्करः। एकः एव जनः कार्यभेदेन तस्य विविधानि नामानि परिकल्पितानि भवन्ति। तथैव कुन्दप्रसवेन माघः, तथैव कालोऽपि कार्यभेदात् अनेकरूपेण परिवर्तते, अनेकरूपताम् अनेकाविधानं च प्राप्नोति। कुन्दप्रसवेन माघः, अनेकाश्रितवः पश्चाश्च अहोरात्राः भवन्ति। सर्वमेतत् आकलय्य वक्तुं शक्यते यत् कालशक्तिरेव क्रियासन्निधानेन सर्वं भेदाय प्रयोजयति। पुनश्च उक्तमस्ति, आरम्भस्य क्रिया चैव निष्ठा चेत्यभिधीयते धर्मान्तराणाम् अध्यासभेदात् सदस्यात्मनः। अर्थात् उत्पत्तेः प्राक् सर्वोऽपि पदार्थः असदात्मा भवति, पश्चात् सदात्मा जायते। एतन्न्यायमतानुसारं सदसदात्मनः पदार्थस्य धर्माणां समारम्भः एकस्मिन्नेव काले अध्यासभेदात् जायते। तत् कालः आरम्भस्य एकत्वैव समाविष्टो भवतः आरम्भकालः क्रियायाः कालः भवतु। उभयोः समुच्चयात् तादात्म्याच्च नानाविधाः भेदाः सम्पद्यन्ते। अत्र भर्तृहरिरपि स्वकीयं मतम् उपस्थापयति। स च ब्रूते क्रियोपाधिश्च सन् भूतभविष्यद्वर्तमानता
एकादशभिराकारैः विभक्ता प्रतिपद्यते। सर्वाः क्रियाः पूर्वम् उत्पन्नाः पश्चात् ध्वस्ताः इति सार्वजनीनो अनुभवः। सैव क्रिया कालस्य उपाधिर्भवति, तेनोपाधिना कालः एकादश भागैः उपचरिते। स च भूत भविष्यत् वर्तमान इति मुख्यरूपेण त्रिधा विभागः भवति। स्पष्टमेव कालस्य भूतभागः, अयं कालः भूतकालः इति व्यवहारः, अयं कालः भविष्यत्कालः इति व्यवहारः, अयं कालः वर्तमानकालः इति व्यवहारः। अत्र भूत भविष्यत् वर्तमान विषये अस्माभिर्बहुधा श्रुतमस्ति, तथापि आचार्येण भर्तृहरिणा तत्र गूढतराः विभागाः प्रतिपादिताः। ते च विभागाः इदानीं कथं सन्ति तेषां ज्ञानाय वयं प्रवृत्तामहे। अत्र भूतः पञ्चविधः भवति, भविष्यञ्च चतुर्विधं भवति, वर्तमानोऽपि द्विविधः भवति। एवं प्रकारेण कालः एकादशभेदाय परिकल्प्यते। भूतस्य पञ्चविधम्, एकं सामान्यभूतं, द्वितीयम् अद्यतनभूतः, तृतीयस्तु अनद्यतनभूतः, चतुर्थः अद्यतन अनद्यतन समुदायरूपः एवं क्रमेण वर्तते। भविष्यन्नपि भूतभावः अर्थात् वस्तुगत्या भविष्यति तस्य सत्ता, परन्तु आरोपेण भूतत्वं परिकल्प्यते। अयं च पञ्चमः भेदः आरोपमूलकः, अतएव गौणः। भविष्यञ्च चतुर्भुजं, स च भविष्यभेदः पूर्वदेव अवगन्तव्यः। सामान्यम् अद्यतनम् अनद्यतनं मिश्रम्। अत्र आरोप्यमानं नास्ति। कथमिति कस्यचिदेव भेदस्य परिज्ञानं स्वकल्पनया कर्तुं न शक्यते। यावन्तो भेदाः भेदव्यवस्था च वर्तते, सा च व्यवस्था सूत्रानुरोधेन सूत्रोपक्रमेणैव भवितुमर्हति। अत्र एकः भेदव्यवस्थायाः विशेषः अनुक्रमः नास्ति, अतः इमे एव भेदाः भवन्ति। वर्तमानोऽपि द्विविधः अस्ति, एकः मुख्यरूपेण वर्तते, अपरः आरोपरूपेण वर्तते। तत्र सूत्रमस्ति वर्तमान सामीप्ये वर्तमानोद्वा, अर्थात् यत् वर्तमानस्य सामीप्यमस्ति तत्र वर्तमानोद्भावो भवति, तत्र आरोपः वर्तमानस्य क्रियते। अतः वर्तमानस्य प्रयोगव्यवस्थायाः अपि बहुविधाः परिकल्पाः भवन्ति। तत्विषये राजा बभूव, अभूत, भूमिः इत्यादिषु सामान्यभूतस्य प्रयोगः स्पष्टम् उपलभ्यते। तत्र अयं भूतः लुङ्लकारेण, लुङ् इति सूत्रेण लुङ्लकारेण समाख्यातो भवति। अद्यतनो द्वितीयः अद्य आगमत्, अद्यागतो वा, तस्य उदाहरणं स्पष्टमेव। अनद्यतनस्तु तृतीयः ह्यः अगच्छत्। एवं प्रकारेण अस्यापि अभिप्रायः अवगन्तव्यः। तत्र यत् मिश्रव्यवस्था अस्ति, अद्यतनकालोऽपि अनद्यतनकालोऽपि मिश्रव्यवस्थापि भवति। यथा देवदत्तः एतद्दिनं यावत् त्रिभिर्दिनैः कटमकुर्वत्। अत्र लुङं बाधित्वा प्रयत्वात् लङ् विधानं भवति। कुत्रचित् भविष्यदपि काले अधिदेशवशात् अभूत् तद्भावेऽपि लुङः विधानं दृष्टं। यथा देवश्चेत् अवर्षीत् तदा धान्यम् अवास्मः। अत्र आशंसायां भूतवच्च इति सूत्रेण आदिदेशिकं विधानम् अस्ति, अतः आरोप्यमूलेन बहुविधाः भेदाः सम्भवन्ति। पुनश्च भविष्यदपि बहुविधाः, भविष्यदपि पुनश्च भविष्यदपि कालः बहुविधाः वर्तते। एकं सामान्यम् अद्यतम् अनद्यतनम् अद्यतानद्यतनम्, अत्र मिश्ररूपेण चतुर्धा भवति भेदः अस्य। भविष्यत् सामान्यं स्पष्टमेति भविष्यद्वृष्टिः, अद्यवृष्टेः स्वावृष्टेः परस्वावानरणः न वर्तते, अतः भविष्यत्कालः अवगन्तव्यः। अतः लिट् शेषे च इत्यनेन सूत्रेण लिट् लकारः अवगन्तव्यः। अद्य कान्तः कृतान्तो वा दुःखस्यान्तं करिष्यति। अद्य इति निर्देशात् अद्यतनकालः स्पष्टः, अत्रापि लिट् लकारः वर्तते। स्वः आगन्ता इत्यादिषु तु स्वपदसन्निधानात् अद्यतनं नास्ति, अनद्यतनम् अस्ति, अतः अनद्यतनं भविष्यम् अनद्यतनं भविष्यम् आकलनीयम्। अत्र एके श्लोकम् अद्यतन अनद्यतन उभयस्यापि भविष्यत्कालस्य सम्मिश्रणं पश्यामः। एकं वाक्यमस्ति गुरुजनपरतन्त्रतया दूरदेशम्, एकं वाक्यमस्ति गुरुजनपरतन्त्रतया दूरतरं देशम् उद्यतो गन्तुम् अलकुलकोकिलललिते नैष्यति सखी सुरभिसमयेषु। अद्य स्पष्टमस्ति यद् अद्यतन भविष्यत्कालः प्रतीयते।
कथमिति गुरुजन परतंत्रतया दूरदेशम अद्य स्पष्टमस्ति यद् अनद्यतन भविष्यत् कालः प्रतीयते। कथमिति चेत् गुरुजन परतंत्रतया दूरतरम देशम उद्यतो गन्तुम् अतएव नैष्यति इति प्रयोगः। परं तत् काल विशेषस्य विवक्षापि नास्ति। अद्यागमिष्यति वा न वा आगमिष्यति संभावनापि नास्ति, परन्तु संभावनायाः वारणमपि कर्तुं न शक्यते। तेन अद्यापि संभावना अस्ति, अद्य संभावना नाप्यस्ति। अतः मिश्रणभावः स्पष्टरूपेण परिलक्ष्यते। क्वचित्तु समेषां भविष्यत्कालानां सहैव प्रतीतिर्जायते। यथा तदर्थम् एकम् अत्यन्तं प्रसिद्धं श्लोकं वयम् आकलयामः। तत्र रात्रिर्गमिष्यति भविष्यति सुप्रभातं भास्वानुदेश्यति हसिष्यति पंकजश्रीः इत्थं विचिन्तयति कोशगते दुरूपे हा हन्त हन्त नलिनीं गज उज्जहार। अत्र किमस्ति अवलोकनीयं रमणीयः भावः किमस्ति, रात्रिर्गमिष्यति। इदानीं रात्रिरस्ति, अनन्तरं किं भविष्यति, रात्रिर्गमिष्यति। पुनश्च किं भविष्यति, सुप्रभातं भविष्यति। पुनश्च अत्र रात्रेः पूर्वार्धः कालः अद्यतनः कालः, तस्याः पश्चिमार्धो भाविदिनञ्च अनद्यतनकालः, तौ च गमिष्यति भविष्यति इति क्रियाद्वयेन प्रतीयते। अतः समुदायत्वेन प्रतीत्या तत्र समाहारः स्पष्टरूपेण परिलक्षितो भवति। एवं प्रकारेण भविष्यत्कालस्य भेदाः अवगन्तव्याः। वर्तमानं तु द्विविधं, तथा अस्माकम् अनुपदमेव प्रतिक्षणमेव अत्यन्तं शीघ्रमेव तस्य प्रतिपादनं कृतमस्ति। वर्तमानसामीप्ये वर्तमानोद्वा इत्यादि सूत्रं तत् मुख्यरूपेण आधारं वर्तते। तत् इत्यादि सूत्रं मुख्यरूपेण आधारः वर्तते। अत्र सर्वत्र एकोऽपि कालः, स च कालः शब्दब्रह्मणः स्वतन्त्रासक्तिः अस्ति। अत्र भवद्भिः स्पष्टमेव अवलोकितमस्ति यत् सर्वत्र क्रियायाः सन्निधानम् अस्माभिः उपलब्धं। क्रियायाः सन्निधानेन सर्वेपि भेदाः काले उपगताः भवन्ति। पुनश्च इदम् अवधेयं भवति यदि अयञ्च कालः इत्थं वक्तुं शक्यते, अयं कालः षड्भावविकाराणां जनकः अस्ति। परन्तु सनकादि ऋषीणां विषये एका चर्चा श्रूयते। इमे सनकादयः सदैव अनवरतं 5 वर्षोऽपि मिताः भवन्ति। परन्तु के भवन्ति ते तु पूर्वेषामपि पूर्वजाः भवन्ति। तेषां 5 वर्षोऽपि मिता अवस्था परिलक्ष्यते। तत् किमस्ति कारणं, तत् तेषां जन्म जातं, तेषां स्थितिः जाता, तत् परिणामोऽपि जातः, तत् वर्धनमपि जातं। परन्तु शब्दमाहात्म्येन, शब्दशक्तेः मन्त्रशक्तेः माहात्म्येन वर्धनोपक्रमे यदा 5 वर्षाः तेषां सम्पन्नाः, तत्रैव कालप्रभावः तैः स्वकीयेन तपसा वञ्चितः। अतएव तेषां 5 वर्षत्वमेव अङ्गीकृतं भवति। कथनस्यमभिप्रायः यद् पूर्वस्यां कारिकायाम् अस्माभिरधीतम् अनादिनिधनं ब्रह्म सत्तत्त्वमक्षरं विवर्तते अर्थभावेन प्रक्रिया जगतो यतः। तत् विवर्तते अर्थभावेन विवर्तस्य उपक्रमः कया शक्त्या भवति, सा च शक्तिः अस्ति अविद्याशक्तिः अस्ति। या अविद्याशक्त्या तत् विवर्तः विरुद्धव्यवहारः उपाद्यते। विरुद्धव्यवहारेष्वपि तत् नानाविधाः भेदाः अवलोक्यन्ते परिलक्ष्यन्ते। तत् समेषां नानाविधानां भेदानां मुख्यं किमस्ति कारणं, मुख्यं कारणमस्ति काल एव। अयं कालः सर्वस्य नियन्त्रा, सर्वस्य हर्ता, सर्वस्य उत्पादकः इत्यस्माकम् अत्यन्तं स्पष्टं सम्पन्नमेव। पुनश्च अत्र कालविषये किमपि परिलक्षयामः। अत्र कालविषये सर्वत्र धातूनां समावेशः व्याकरणशास्त्रस्य प्रक्रियायां वर्तते। कथमपि यायाः क्रिया भवन्ति सर्वाः क्रियाः कालविशिष्टाः भवन्ति। अस्माकम् अनुपदमेव इदानीं प्रतिपादितमासीत्। अस्माभिर्प्रतिपादितमपि कालस्य यत् क्रियायाः संसर्गविशेषः भवति, अतः संसर्गविशेषेण भेदव्यवहाराः परिलक्ष्यन्ते। एवं प्रकारेण वयम् आकलयामः। अस्य पाठस्य उपसंहारे एवं निश्चयं कुर्मः यद् कालशक्तिरेव सर्वस्य भेदस्य व्यवहारस्य
जनिका अस्ति। तदेव उक्तं भर्तृहरिणा अध्याहितकलामिश्र कालशक्ति उपासिताः इत्यादि। अतः अनेन पाठेन वयम् अस्य निश्चयम् एवं कुर्मः यत् शब्दब्रह्मणः अविद्याशक्तिवशात् विगारः तु न विवर्तः उत्पद्यते, तत् विवर्तोपक्रमे भेदाः परिलक्ष्यन्ते, नानाविधाः क्रियाः परिलक्ष्यन्ते, तत् अनेकाः अवस्थाः परिलक्ष्यन्ते, संसारस्य बहुविधत्वं विश्वात्मत्वं परिकल्प्यते। अतः विश्वपदेन सर्वस्य व्यवहारोऽपि भवति। तत् विश्वात्मरूपेण अस्य ब्रह्मणः परिवर्तनस्य विवर्तस्य वा साधनस्य कश्चित् चेदुपायः सजुपायः काल एव। अत्रैव अस्मिन् पाठे विरतिम् आकलयामः।